गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुशयुगमगस्तस्य तदतो हराब्दं ध्यायेद्यो हरमहिषेमन्मतकलाम् ससत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमन्त्रेभ्यः किरणनिकुरुम्बामृतरसम् रुदित्वा मादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिपैव ज्वरपुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिलेका तन्वीं तपनससि वैश्वानरमयीं निषण्णां शरणामप्युपरि कमलानां तव कलाम् महापद्माशव्यां मुदितमनमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरी भवानि त्वं दासे मयि वितरवृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिलियः तदैव त्वं तस्मै विसृजसायुज्यवदने मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजपदा त्वया भूत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शक्ये हृतमभूत् यदे तत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुजाभ्यामानम्रं कुटिरशशिचूडालमकुटम् जगत्सूते दाता हरिरवतिरुद्राक्षपयते तिरस्कुर्वन्नेतस्वमतिवपुरीशशिरयति सदा पूर्वं सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य षड्सरितयोर्दूरदितयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयो या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिराहेते सस्वन्मुखयुतकरोतं समकुटा विरिञ्चि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं हीनासो भजति धनदो याति निधनम् इरन्द्री माहेन्द्री विदतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्परिरसो जपो जल्पः शिल्पं सकलमपि मुद्राविरचना गतिः प्रादक्षिण्यग्रहणवसनाभ्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्याय सवभवति यन्मे विलसितम् सुरामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे दिविसतमकार्याधीशदः करालं यक्षेरं कवलितवगनकालकलना न शम्भो सन्मूलं तव जननि ताटङ्कमहिमा कठोरे कोटीरे स्खलसि जहि जम्बारि मकुटम् प्रणम्रे श्वेतेषु वृषभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेवोद्भूताभिर्विनिविरणिमाद्याभिरविरः विषयके नित्ये त्वां सदा भावयति यः किमाश्चर्यं तस्य विनयेन समृद्धिं प्रणयतः महासंवर्पाग्ने विरचयति नीराजनविधिं चतुष्षष्ट्यातन्त्रैः सकलमतिसञ्जाय लोकनम् प्रसवपरतन्त्रैः पशुपतिः पुनस्वनिर्बन्धानखिलपुरुषार्थैकघटना स्वतन्त्रं देशन्त्रं क्षितितलमवातीतरविदम् शिवशक्तिः कामः क्षितिरगरविस्मितकिरणः स्मरो हंसचक्रस्तदनुषपाणामारहरयः मणिवृल्ले गालिस्तिस्तुभिरवसानेषु प्रणिताः भजन्ते वर्णासे तव जननि नामावयवदाम् स्मरं योनिं लक्ष्मीं श्रीजयमिदमादौ तव मनोः गिरारेते नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरविश्रुतधारामुदिशतैः शरीरत्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतशेषशेषित्रयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसफलानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुस्सारथिरसिस्त्वम् आवस्त्वं भूमिस्त्वयि परिणतायां नैपरम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिरानन्दाकारं शिवयुगति भावेन विवृषे तवज्ञानचक्रस्थं तपनस्यसि कोटिद्युतिधरम्
परं शम्भुं वन्दे परिमिलितपार्श्वं परजिता यमाराध्यन् भक्त्या रविशसि शुचीनामविषये यदा लोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवी शिवसमानविरसिताम् ययोः कान्यायान्त्या रसितिरेणसारूप्यसरणे विदुरान्तर्द्वान्ता विलसति च कोरीव जगति समन्वीलत्संविष्टमलमकरन्दैकरसिकम् भजेऽहं सद्वन्तं किमपि महतमहारसचरम् यदा लाभादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमध्ययनपयैव तव स्वाधिष्ठाने बुधवामधिष्ठाय विरतम् तमेवे संभक्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दया दाया दृष्टिशिशिरमुपचारं दर्शयति तदित्वं सत्याग्निरपरिपन्ति स्फुरणया स्फुरन्नानारत्नाभरणपरिणतेतरदंशम् तवस्याहमेकं कमपि परिपूर्णैकशरणम् निषेवे वर्षन्तं हरवीरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यकरया सहात्मानं मन्ये नवरसमहाताण्डवरटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाताभ्यां यज्ञे जनकजननी वज्रकलितम् तदैर्माणिक्यत्वं गगनमणिविसान्द्रघटितम् किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीरे यच्छायाचूर्णसबलं चन्द्रसकलं तनुः सौनासीरं किमतिनविपद्मातिरिषणां दुनोतु त्वाङ्गं न स्तुलितदवितेन्द्रियवरवनं घनसिद्धस्लक्ष्णं चिपुरनिकुरुम्भं तव शिरे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मध्ये फलमदनवाटी विडविनां तनोतु क्षेमनस्तव वदन सौन्दर्यहरि परिवाहस्तोत्रसरणिर्वसीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरीभारतिमिरा विषावृद्धैर्गन्धीकृतविवनवीनाथकिरणम् अरारे स्वाभाव्यदलितलभससीविरतैः परिणितं ते वक्त्रं परिहसति पङ्के रुहरुचिं तदस्मेरे यस्मिन् दशनरुचिञ्चतरुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुरिः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुरघटितं चन्द्रसकलं विपर्यासन्न्यासादुभयमपि सम्भूय च कृतः सुधालेखस्यूति परिणमतिराकाहिमकरः भ्रुवो कुग्ने किञ्चित् भुवनभयभङ्गविरसनिः त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये करकरगृहीतं प्रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति विपुलान्तरमुमे अहसूते सव्यं तव नयनहातात्मकतया क्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दलदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसविषयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोज्याकुवलयैः कुलाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्सन्नाम व्यवहरणयोग्या विजयते प्रवीणां सन्दर्भस्तवकमकरन्दैकरसिकं कटाक्षव्याक्षेपग्रहणकलभोकर्णैवलम् अहं चन्द्रौ दृष्ट्वा तव नवरसास्वादतरलौ असूय संसर्गादलितनयनं किञ्चिदरुणम् शिवे शृङ्गारादलितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहीर्यो गीता सरसिरो सौभाग्यजयिनी सखीषु स्मेरापे मयि जननि दृष्टिश्च करुणा करे गगनाभ्यनं गगनैकवक्ष्माणि ददति पुरा मे तु चित्तसमरसनिद्रावणपरे इमे नेत्रे गोत्रादरवति कुलोकं सकलिके तवा कर्णाकृष्टस्मरसरविलासं प्रलयतः विभक्तत्रैवर्णं व्यतिकरितलीलाञ्जनकया इवाति त्वन्नेत्रकृतेमिदपि सा न दयते पुनः स्रष्टुं देवान् लुरिनहरिरुद्रानुपरतां
रजसत्त्वं विप्रक्तमैति गुणानां त्रयमिव पवित्रीकर्तुं नमः पशुपतिपराधीन हृदये दया मित्रैर्नेत्रैररुणधवलश्यामरुचिभिः नदसो नो गन्धाधवनतले तीरुगमयम् त्रयाणां तीर्थानां मुखनयस्य सङ्केतमनकम् निलेशोन्मेषाभ्यां प्रलयमुदयं याति जगति तदैर्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिवृतनिमेषास्तव दृशः तवावर्णे कर्णे जपनयनपै शून्यचकिताः विलीयन्ते लोये विषमकेशाः सफलिताः इयं च श्रीभद्रशतपुरकवाटं कुवलयम् जहाति प्रत्यूषे विशितविघटैः प्रविशति दृशादारी यस्यादललितमीनोपलरुचा दवीयां संतीनं सभयगोपयामावतिशिरे अनेनायं धन्यो भवति न च ते हानिर्यत परेवा हर्येव समकरनिपातो हिमकरः अरारन्ते बालीयुगलमकराजन्यतनये न केशामादत्ते कुसुमसरकोदण्डकुतुकम् केरक्षीणो यत्र श्रवणपथमुल्लङ्घ्य विलसति पाङ्गव्यासङ्गो दिशति सरसन्धाननिशनाम् स्वरजह्नाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये नवमुखमिदं मन्मथरथम् यमारुह्यद्रव्यामयतमकेन्दुचरणम् महावैरो मारः ब्रह्मपतये सज्जितपते सरस्वत्या सूक्ति प्रमृतलहरी कौसलहरी पिबन्ता सर्वाणि श्रवणचुल्काव्यामविरलम् चमत्कारश्लाघा चलितशिरसा कुण्डलगणो जरत्कारैस्तारैः प्रतिवचनमाचष्टैव ते असौ नासा वंशस्तुहिनगिरिवंशध्वजपटि प्रदीयो नेदीय फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता शशिरगणविश्वासगलितम् समुद्या यत्तासां भगिरपि समुक्ता मणिधरः प्रकृत्या रक्ताय स्तव सुदति दन्तच्छदरुचे प्रविशे सादृश्यं जलयतु फलं विद्रुमलता न बिम्बं तद्बिम्बं सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा त्रणे जिह्वा दैत्या नवहृतशिरस्त्रैः कवचिभिः निवृतैः चण्डांस त्रिपुरार निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिशतकलाः विलीयन्ते मातस्तव वदनताम्बूलकमलाः विपञ्चा गायन्ति विविधमवदानं पशुपते स्वयार्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलकिततन्त्रीकलरवां निजां वीणां वाणीमुचिरयति शोलेन निकृतं कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मुहुरदरपानाकुलतया करग्राह्यं शम्भोर्मुखमुखवृन्दं विसुते करङ्कारं भ्रूमस्तव शुभ्रमौकं व्यरहितं भुजाशेषा नित्यं पुरदमय सौन्दर्यं सरसिजवसौ विवरणैः नटेभ्यः सङ्क्रस्यं प्रथममदनादन्तकल्पो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया
नकानामुद्योतैर्नवनलिनरा अमूते वक्षोजा संदेह स्पंदो नगपति पदाके मनसिनः पिबन्तौ तौ यस्मादलितवयो संगरसिकौ कुमारा वज्रापि स्त्रियवदनाट्यौ सदनौ वहत्यं वस्तम्बेरमरदुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलाहारलतिकाम् तव सन्यं मन्ये धरणिधर कन्ये हृदयतः पयः वारा वारा परिवसि सारस्वतमिव दयावत्या कृषे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनोभूतं व्योमं प्रविशनामिं कुहरिणि शिरो गङ्गावर्तनसनमुकुलरोमावलिलता कलाबालं कुण्डं कुसुमसरतेजोहुतभुजः रते लीलागारं किमपि तव नाभिर्गिरिसुखे विलद्वारं सिद्धेर्गिरिसनयनानां विजयते निसर्गक्षीणस्य स्तनतटबलेन प्रमुजुषो नमन्मूर्ते नारी तिलकसनकैस्तुत्यतैव चिरन्ते मध्यस्य त्रितटिनी दीनकरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुजौ सद्यस्विद्य तटकटितकूपा समिदुरौ प्रशन्तौ दुर्मूले कनककलशाभौ कलयता त्रातुं बङ्गादलमिति वलग्नं तनुभुवा त्रिराद्धं देवी त्रिवलिवल्लिवा गुरुत्वं विस्तारं श्रीधरपतिविजाम्बादाचिद्य त्वरिहरणरूपेण निदते अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीम् इलम्ब प्राग्भारस्थगयति लघुत्वं नयति च शरीराणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामौरुभ्यामभयमकिञ्चित्य भवति सुकृताभ्यां पत्युप्रणति कठिनाभ्यां गिरिसुखे किजिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं त्रिगुणसरगर्भौ गिरिसुखे विशङ्गौ जङ्गेते विषमविसिको बाणमुद्रुता यदग्रे दृश्यन्ते दशशरफलापालविवलि प्रह्लादच्छद्मानसुरमकुटसानैकनिशिता सुलीलामूर्धानो ददति तव योऽशेखरतया ममापेदो माता शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाचूटतटिनी ययो लाक्षा लक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालट्टकवते असूयत्यत्यन्तं यदविघ्नाय सुवये पशूनामीशानां प्रमदवनकण्ठे गिरिहरे वृषा कृत्वा गोत्रस्खलनपथवैलक्ष्यनमितं ललाटे वक्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः गिरिगिरिगणैः हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां मित्राणां निशिशर्मभागे च विशदौ परं लक्ष्मीपात्रं श्रियमतिसुगन्धौ समयिनां
सरोजं तत्पादौ जननि जयतः चित्रमिदं पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्मि कठिनकमटीकत्वरतुलां कथं वा पाणिभ्यामुपयमनकाले पुरगिदा यदा दायस्यस्तं दृशति दयमानेन मनसा नटैनाथस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत युवते चण्डचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमणिसमह्नाय ददतौ ददाने दीनेभ्यः श्रियमणिसमासानुसदृशीम् अमन्तं सौन्दर्यं प्रचरमुदनुगमयति तवास्मिन् मन्दारस्तवकसुभगेयाभिचरणे निमज्जन्मज्जीवकटनैश्चरणैश्चरणः पदन्यासक्रीडा परिचयविवादब्धु मनसः सलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितत् चलादा चक्षाणं चरणकमलं चारुचरिते कदास्ते मञ्चत्वं ब्रूहिणहरिसुतेश्वरकृतः शिवः स्वच्छच्छाय कपटकटितप्रच्छदपटः त्वदीयानां वासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रसैव दुसान्तोऽमृतम् अराळाकेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचिते वृषदुपरशोभा कुचतटे वृषं तन्वी मध्ये कुतुररसिजारोहविषये जगत्त्रातुं सम्भोजयति करुणाकाशि करुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिर्कर्पूरैर्मरकटकर्णं निपीडितम् अतः प्रतिदिनमिदं रघुतमुखरं विधिर्भूयो भूयो निवेदितं तव बुधे पुरारातेरन्तः पुरमसितरत्सचरणयो सपर्या मर्यादा तरलचरणानां सुलभा तलामेतेहितासमकमनासिमतुरा तव द्वारोपान्तः सिद्धिर्मायाभिरमणा सललं कैलात्रं कटि कटि भजन्ते न कवयः श्रियो देव्या भोवानभवति पतिरैर्वदनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाकृतेरीं गृहिणीमागमविदो हरे पत्नी पद्मानः सहचरे भद्रजनया तुरीया कापि त्वं दुरधिगमनिसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी तदा काले माता कथय कलिता रक्षकलसं पिबेयं विद्यार्थी तव चरणनिर्देशनजलम् प्रकृत्या मोकानामपि च जगदाकारणतया कदां देवानि मुखकमलताम्बूलरसतं सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते तदे महानिहत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपासलिनकरः करानन्दाभिख्यां रसयति रसं गर्भजनः प्रदीपज्वालाभिर्विसरणीराजननिधिः सुधासूते चन्द्रोपलजलवैरग्यरचना स्वकीयैरम्बोधिसलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिर्यं विदेदित्यस्मेरे निरवलिगुणे नीतिनिपुणे निराधारज्ञाने नियमपरचितैकनिलये इयत्या निर्मुक्ते निखिलनिगमान्तस्तुतपदे निरादज्ञे नित्ये निगमयमधीयां सुरिमिमाम् इति ఏది రాదంటది అన్నీ వస్తాయి.
నోట్ ఎడిపోయింది కళ్ళు ఓటాయి కళ్ళు పుస్తనే తగ్గినాను ఆ ఎక్స్ప్రెస్ ఇప్పుడే పోతుంది బేబీ అంతా వెళ్ళిందంటే అది ఇప్పుడే పోతుంది అతను వేయకుండా ఎక్కడికి వెళ్ళిందట అతను అదే ఆడిప్పుడు కొరియరు అది చెప్పండి కోడ్ చెప్పండి అది బాగా తోలి లక్ష్మి దేశంలో వాటర్ సప్లై చేయి నేను దోద ఫోను పట్టుకెళ్ళింది అనుకుని ఎంత చేస్తా ఫోను అతను నిల్చొని చూసాక ఆ ఫోన్ వస్తుంది రేట్ ఆన్ చేసి లైవ్ వెళ్ళిపోయింది అవును ఆడుకుంటే బాగుంది రికార్డ్ అవుతుందా లైవ్ లైవ్ అది చేస్తుంది మధ్యలో బ్రేక్ అయింది మళ్ళీ చెప్పండి అంటే ఇప్పుడు అమ్మవారు వచ్చితే అమ్మవారికి ఏ ఊరికి వీడియో బేబీ బయటకు వెళ్ళిందట కలిపోయి ఎక్కడెక్కడ ఉన్నావు నువ్వు బయటకు కాకపోతే పెట్టిందంటే వచ్చి అడ్జస్ట్ అవుతాను మన పిల్లలు స్కూల్ దగ్గర ఉంటారు అనుకుంటే రావచ్చు అంటే ఇంకేముంటుంది వచ్చినా అమ్మవారికి
అంత ప్రశ్న అందుకే ఇప్పుడు వచ్చేసి శుక్రవారం నా నెంబర్ ఎక్కించు 9490 510 లక్ష్మి నేను సుకన్యాలమ్మ తెలియదు అబ్బా మీకు మీరు నాకు తెలుసు కానీ పేరు తెలియదు భానురేఖ వేదవతి కానీ అందరూ అమృవతి ఆ వేదవతి ఒక బాగుంది పేరు మంచి పేరు చెప్పినప్పుడే ఆ పేరే చెప్పుకుంటే ఇంట్లో పిలుచుకుంటారు చూడు ప్లాస్టిక్ ఇచ్చింది కాదు అడుగు నేను ఒప్పుకోను తర్వాత ఏడబెట్టాలి మళ్ళీ గాజు పెట్టు గాజు గాజు ఇచ్చారు ఎంత మీ నెంబర్ ఎంత ఉన్నాయి కదా 9497 గాయ్స్ పారాయణ టైం అవుతుంది గాయ్స్ స్టార్ట్ చేయండి ఓకే నా తీసారా తీసాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే శివాభ్యాం హస్తోక త్రిభువన శివాభ్యాం హృది పునః భవాభ్యాం ఆనంద స్ఫురదనుభవాభ్యాం నకిరియం గలంతి శంభోత్వచ్చరిత సరిత కిల్బిషరజో గలంతి దీకుల్యా సరణిషు పతంతి విజయతాం విసంతి సంసార భ్రమణ పరితాపోపశమనం వసంతి మచ్చేతో భువి శివానంద లహరి త్రయీ వేద్యం హృద్యం త్రిపురహరమాద్యం త్రినయనం జటాపాలోదారం జలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయ భావం పశుపతిం శిరారంభం సాంబం శివమతి విలంబం హృది భజే సహస్రం వర్తంతే జగతి విబుధా శూద్ర ఫలదా నమన్యే స్వప్నే వా తదను శరణం తత్కృత ఫలం హరి బ్రహ్మాదీనామపి నికటరాజామ సులభం చిరం యాచే శంభో శివ తవ పదాంభోజ భజనం స్మృతౌ శాస్త్రే వైద్యే చతురకటికాగాన ఫలితౌ పురాణే మంత్రే వా స్తుతి నటన హాస్యేష్వ చతురః కథం రాజ్ఞాం ప్రీతిర్భవతి మయి కోహం పశుపతే పశు మాం సర్వజ్ఞాం ప్రజిత కృపయా పాలయ విభో
गतो वा मृत्पिण्डोऽप्यनुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनम् वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्बोजं शम्भोर्गज परमसौख्यं गजसुधी मनस्ते पादाब्जे निवसतु वचस्तोत्रप्रणितौ करश्चाभ्यर्चायां श्रुतिरपि कथा कन्ननविदौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिवजाने परमतः यथा बुद्धिविसुप्तौ रजतमिति काचास्मनिमणिर् जले वैश्ये क्षीरं भवति मृगतृष्णासु सलिलम् तदा देव भ्रान्त्या भजति भवगण्यं जडजनो महादेवे सन्त्वां मनसि च नमत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्धं जडमतिः समर्प्येकं चेतः सरसिजमुमानाथ भवते सुखेनावस्थातुं जनैः न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मसकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेत् हृदयमिह किन्तेन वपुषा वटुर्वा गेली वा यतिरपि जटी वा तदितरो नरो वा यत्कश्चित् भवतु भव किन्तेन भवति यदीयं हृत्पद्मं यद् भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि बले वा त्रिशिखरे जले वा वह्नौ वा वसतु वसते किं वदफलम् सदा यस्यैवान्तः करणमपि शम्भो तव पदे सिद्धं चेद्योगोऽसौ सः परमयोगी स च सुखी असारे संसारे निज भजन दूरे जडधिया प्रमन्दं वामन्दं परमकृपया पातुमुचितं मदन्यः को दीनस्तव कृपण रक्षाति निपुणः वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमतपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मम दमनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवदयाविमुखा दुरासा भूयिष्ठां विधिरपि मसक्तो यदि भवान् शिरस्तद्वैदात्रं न खलु सुहृतं पशुपते कदा वा निर्यत्नं तरणमुखेनैव लुलितं किञ्चित् दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कं सम्रक्ष्यं सकलभुविदैन्यं लिखितवान् विचार को वा मां विशद कृपया पाति शिवते कटाक्ष व्यापारः स्वयमपि च दीनावनवरः फलदाहुन्यानां मयि करुणया वै विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषाम् निलिम्बाणां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तः स्वन्मूलं पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदासा च कियति कदा वा मद्रक्षामस्मरणापूरितदृशा दुरासा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं नायकनयति कस्योपकृतये वदेयं प्रीतिश्चेतव शिवपुत्राः खलु वयं सदा मोहाढव्यां चरति युवतीनां कुचगिरौ नटत्यासा साका स्वटति जटिति स्वैरभवितः कपालिं भिक्षो मे हृदयकटिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो दुर्विसंवादानां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गगलितां
स्मरारे मच्चेत स्फुटपटकुटीं प्राप्य विसदाम् जय स्वामिन् शक्त्या सह शिवगणैरेतविभो प्रलोभाद्यैरक्तामरणपरतन्त्रोदनिगृहे प्रवेशो दुःखः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपां करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विदित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगतान् अदृष्ट्वा तत्खेदं सहे शङ्कर विभो तदा वा कैलासे कनकमणिसौधे सहगणैः वसन् सिंहोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगतम् विदातॄणां कल्पान् शरणमिव विनेष्यामि सुखतः सवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलीभिर्मदकलमहोक्षस्य बहुभिः स्थितं नीलग्रीवं त्रिनयनमुमाशिष्टवपुषम् तदा त्वां पश्येयं करधृतमृगं कण्ठपरशुं तदा वा त्वां दृष्ट्वा गिरिशतव भव्याङ्गियुगलम् गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याग्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्मादेवमुदमनुपविशामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजामरसुरभिचिन्तामणिगणे शिरस्थे सीतांसौ चरणयुगलस्थे किल शुभे कमर्दं दास्येऽहं भवदत्तं मम मनः सारूप्यं तव पूजने शिव महादेवेति संकीर्तने सामीप्यं शिवभक्ति दुर्यजनता साङ्गत्य सम्भाषणे सालोक्यं च चराचरात्मकतनुज्ञाने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् तत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम् त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो ईशामे जितचाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थिताम् शम्भो लोकगुरो मदीय मनसः सौम्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पाचरे विष्णुता गन्धे गन्धवहात्मता न भजने वर्गीत्वाध्यक्षता आर्थे काञ्चन गद्वतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालम्बा परमोपकारकमिदं त्वेयं वसूनां पते पश्यन् कुक्षिगतान् चराचरगणान् भाग्यस्थितान् रक्षितुं सर्वामत्यपलायनौषधमतिज्वालहरं हीकरं निक्षिप्तं करलं गलेन गिलितं त्वकीर्णमेव त्वया ज्वालोग्रासकलामरातिवयदक्षेणं कथं वा त्वया दृष्टं किं च करे धृतं करतले किं पङ्कजम्बूफलम् जिह्वायां निहितश्च सिद्धकुटिका वाकण्ठदेशे कृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालम्बा सकृदेव देव भवतस्येवानतिर्वानुतिः पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मातुसं स्वामिन्नस्थिरदेवतानुसरणा यासेन किं लभ्यते का वा मुक्तिरितं कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते तस्याति शम्भो भव धैर्यं चेतुषमात्मनस्थितिरियं चान्यैव कथं लभ्यते पश्यद्देव गणं तत्सन्मुनिगणं नश्यत् प्रपञ्चं लयं
पश्यन् निर्भय एक एव विहरत्यानन्द सान्द्रो भवान् यो दक्षे मधुरन्धरस्य सकलस्य यत्प्रदो योगिनो दृष्टा दृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः निवेदितव्यं मया शम्भो त्वं परमातरङ्ग इति मे चित्ते स्मराम्यहम् भक्तो भक्तिगुणावृते मुदमृदा पूर्णे प्रसन्ने मनः कुम्भे साम्बतवान् विपल्लवयुगम् संस्थाप्य संवित्फलम् सत्त्वं मन्त्रमुदीरयन्निधीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां पुदिमादरेण सुमनः सङ्गसमुद्यन्मनो मन्दानं दृढभक्तिरज्जुसहितं कृत्वा मदित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमागन्वते पुण्याचलमार्गदर्शितसुधा प्रसन्नशिवः सोमः सद्गणसेवितो मृगधर पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपादो निधिः प्रागल्भ्येन विजृम्भते सुमनसां कृतिः सदा जायते धर्मो मे चतुरङ्ग्रिकः सुचरितः पापं विना सङ्गतं कामक्रोधमदादयो विगलिताः कालः सुताभिश्रुताः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनादे सदा माघे मानसपुण्डरीकनगरे राजावतंसे स्थिते वीयन्त्रेण वचोगतेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदा शिवस्य चरितां पुरासि दिव्यामृतैः कृत्वेदारयुताश्च भक्तिकलमाः साफल्यमागन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिकुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननति प्रदक्षिण सपर्यालोकनाकर्णने जिह्वा चित्तशिरोङ्गिहस्तनयन स्तोत्रैरहं प्रार्थितो मामाज्ञापयतन्निरूपय मुहुर्मामेव वचः गाम्भीर्यं परिकापदं गणधृति प्राकार उद्यगुणं सोमश्चाप्तबलं गणेन्द्रियजयो द्वाराणि चेहस्थितः विद्यावस्तु समृद्धिरित्यविलसमाधि समेते सदा दुर्गाधिप्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्तदुर्गिरिसरो मय्येव वासं कुरु स्वामिन्नाधिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामतजुषो आचर्यमोहादयः तान् हत्वा मृगया विनोदरुचिरा लाभं च सम्प्राप्स्यसि शरण्यमृगकरीन्द्रबन्धो घनसार्दूलविकण्ठनो सजन्तुः गिरिशो विशदाकृतिशेखः कुहरे पञ्चमुखोऽसि मे कुतोभिः चन्द्रासाकिशकान्वितैर्विजवरैः संसेविते शाश्वते सौख्यापादिनिवेदभेदिनि सुधा सारैकरैर्दीपिते चेतःपक्षिसिकामनेज्ञजगुधा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगली मीडे विहारं कुरु आशीर्णेन कराजकान्तिविभवै हृद्यस्वधावैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजा नादान्विसौदान्तरे शम्भुध्यानवसन्तसङ्गिरितुल
सुधा रामेण जीर्णच्छदा सस्ता भक्तिलतार्चना विलसिता पुण्यप्रवासिता दीप्यन्ते गुणकोरकाः जपवचन पुष्पाश्च सद्वासना ज्ञानानन्दसुधामरन्दलहरी सद्विक्फलाभ्युन्नती नित्यानन्दरसालयं सुरमुनि स्वाताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाभिष्कृतं शम्भुध्यानसरोवरं व्रजमनो हंसावतं सस्थितं किं शुद्धाश्रयपल्वलभ्रमणसञ्जातसम्प्राक्षसि आनन्दामृतपूरिता हरवदालोक्यता सैरोवर्णमुखेद्य भक्तिरधिका सर्वोपसर्पिता उच्चैर्मानसकायमानपटली आगम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता संध्यारंभ विजृंभितं श्रुतिशिरः स्थानान्तराधिष्ठिता सप्रेम भ्रमराभिराममसृ तद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शोभावानिकृतं भृङ्गीचाननोत्कडं करिमलग्राहीसुरमाधवा नादयितो महाशितबहुवंशेषुनाथाधृतः सत्कर्षस्वमनोवनेश स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिकोटिहरतां श्रीशैलवासी विभो कारुण्यामृतवर्षिणं गणधिपत् भीष्मर्चिताकर्मठं विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिं नृत्यद्भक्षमयूरमर्दिनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकन्दर सदा त्वमपि मनस्साधकः आकाशेन सिकी समस्तपरिणाम नेत्रकलापीनताग्राही प्रणवोपदेशनिनदैः केलीयोधीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्यागन्मदिनात्ययो हरिकरा गातप्रभूतानका वानो वारिदगर्जितं दिवि सदा वृष्टिच्छटा चञ्चला भक्तानां परितोषभास्वरिदते वृष्टिर्मयूरी शिवा यस्मिन् उज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आद्यायामिततेजसे श्रुतिपदै ये ध्यायसाध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने येयाया किल योगिभिः सुरगणैः येयाय मायाविने सम्यक्ताण्डव सम्भ्रमाय जटिने सेयं नदि सम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनि श्रेयसे सत्यायादिकुटुम्बिने मुनिमन प्रत्यक्ष चिन्मूर्तये माया सृष्ट जगत्त्रयाय सकला नानाविधसंचारिणे सायं ताण्डव सम्भ्रमाय जटिने सेयं नदि सम्भवे नित्यं सोदरपोषणाय सकलानुद्यस्य विश्रासय व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो मज्जन्मान्तर पुण्यकाकफलतः सर्वधर्मान्तरः तिष्ठस्येव हितेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलम् धिक्वालोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यं किं न भवस्य वो घनतरम् कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसपद्मवनं समिच्छति यदा
नीलाम्बुदं चातकः कोकनदप्रियं प्रवीणं चन्द्रं च घोरस्तदा चेतो वाञ्छति मामकं पशुपते चिन्मार्गं लुब्धं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोदस्तोयहृतस्रमेण पतितश्चायान्तरो वृष्टितो दीर्घस्वस्थगृहं गृहस्थमतिभिर्दीनं प्रबुद्धाधिकम् दीपं सन्तमसाकुलस्य सिखिनं सीताहृदस्तं तदा चेतः सर्वभयापहं वरसुखं शम्भोपदाम्भोरुहम् अंकोलं निजबीजसन्ततिरयस्ततोफलं सूचिका साध्वीनै च विगुम्बराभिर्गुणं सिन्धुवल्लभं प्राप्नोति हयता पशुपतेः पादारविन्दद्वयं चेतो मृत्युपेष्यति सदा सारथिर्युच्यते आनन्दसुखिरातनोदिपुरम् नैर्मल्यप्रचारम् वाचा शङ्खमुखस्थितैर्जगरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्वसितेन देववपुषो रक्षां भवद्भावनां पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपते रङ्गस्य पूजायते बन्धुषा मुनिसेचनं पुनरिकोर् दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकमलं नव्योपहारायते भक्तिः किं न करोत्यहो मनसरो भक्तावतंसायते वक्षस्थाडनमण्डकस्य कठिना अस्मारसम्मर्दनं भूभृत्पर्यटनं समस्यस्य कोटीरसङ्कर्षणं कर्मेदं मृदुलस्य तावकपदस्य गौरीपते मच्चेतो मणिपादुकाविहरणं शम्भो सदाङ्गीकुरु वंशस्थाडनशङ्कराभिसरितो वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवदोस्तनोति हृदा निशं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडाब्दं सुदसी प्रपञ्चमखिलं क्रीडामृगास्ते जना यत्कर्माचरितं मया च भवतः प्रीते भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मत्ये स्थितं निश्चितं तस्मान् मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषबाष्पूर स्फुटकुटकर्मितचारुभोगभूमिं चिरपदपदकाक्षि सेव्यमानां परमसदाशिवभावनापतये अमितमुदमुदमूर्धरन्तीं विमलभवत्पदघोषमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिवेणुमेकां जडतापसुधा कलङ्किता कुटिलचरत्वञ्च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्ति किं पात्रम् अर्हसि रहस्य स्वतन्त्रबुद्ध्या परिवसतु सुलभप्रसन्नमूर्तिः अगणितफलदायक प्रभुर्मे जगदधिको हृदिराजशेखरोऽस्ति आरूढभक्तिगुणपुञ्जितभावचापा युक्तैः शिवस्मरणभावनगणैरमोघैः विजित्य किलिशरिपुं विजयी सुरेन्द्रः सानन्दमावसि सुस्थिरराजलक्ष्मीः ज्ञानाञ्जनेन समवेश्य तमप्रदेशम् विद्वा महाबलिगिरीश्वरनाममन्त्रैः यज्ञस्थितं भुजगभूषणं वहन्ति ये पादपद्मनिलये शिवैकराजाः बुधारणमुदमध्यमपेक्षयसि बुधारयेव किं सुमते लभस्व केदारमाकलितमुख्यमौषधीनाम् पादारविन्दभजनं परमेश्वरस्य आशाभाषके चतुर्भासनादि केदोद्युक्ते दिव्यगन्धैरमन्त्रैः
आशासाटिकस्य पादारविन्दं चेतः पेहि वासितं मे तनोतु कल्याणं सचित्रगतिं सर्वैर्हितज्ञमनघं प्रवर्षणाढ्यं चेतस्तुरङ्गमयुर्विजरस्मरारि नेतः समस्तजगतां वृषभाधिरूढा भक्तिर्महेशपदपुष्करमावसन्ति कामकर्मिणीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तदाकः तज्जन्म सस्यमखिलं सफलं च नास्यन् बुद्धिस्थिरा भवितुमीश्वरपादपद्मा सदावधूर्विरविनिवा सदा स्मरन्ति सद्भावनस्मरणदर्शनकीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विन्दे सदुदारिं सविनयां सुहृदं समाश्रिताम् अमसमुत्तरबुद्धिमां प्रभो परगुणेन नवोढवधूमिव नित्यं योगिमनःसरोजदपदञ्चारनमः शम्भो तेन सतं करोरयमरक्षति अत्यन्तं मृदुलं त्वदन्ययुगलम् आमे मनश्चिन्तय ते तल्लोचनगोचरं कुरु विभो हस्तेन संवाहये ये शक्ये सजनिं मनोस्य कठिनं तस्मिन् नतानीति मद्रक्षायै निरीक्षिं कोमलपदन्यासपुराभ्या नोचे दिव्यगुणान्तरेषु मनस्तल्पेषु ययातिषु प्रायत्सत्सु शिलातलेषु नटनं शम्भोऽख्यमन्नं तव कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिः जलधिभिः कञ्चित् कदाकर्णनैः कञ्चिदवेशनैः चन्दिभिः कञ्चित् दशमीदुषैः यः प्राप्नोति मुदा त्वरद्वितमना जीवन् समुक्तः खलु बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमायापते गोरित्वं सखितामुदन्तमानसा चेत्यादिरूपं ददौ त्वत्पादे नयनार्पणं च कृतवान् त्वदेकभागो हरिः पूज्यात् पूज्यतरं स एव विनचे को वा तदन्योऽधिकः जननमृत्युतानां सेवया देवतानां न भवति सुबले सहस्रयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते यैव परमसौख्यं ते विधन्याहरन्ते शिवत्वपरिचर्यासिनाय गौर्या भवमौर्या बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदयहृदये सर्वदा सम्पदस्वम् जलयमननतत्त्वेनवतारयेति न च मनमुग्रयायां दैवरुद्धः प्रवीणः हसनकुसुमपूजा वस्त्रमुख्यां सपर्यां कदयकदयान्ते कल्पयानीन्दुमौले पूजाद्रव्य समृद्धयो विरचिताः पूजां कुर्महे रक्षित्वं न च पाकिलित्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेहं विभो न ज्ञातं पितामहेन हरिणा तत्त्वेन तद्रूपिणाम् हसनं गरलं परीकलापो वसनं चर्म च वाहनं मोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि जराकृताम्बो निधिसेतुबन्धनः करस्थलाजमकृतपर्वताधिपः भवानि ते रङ्गितपद्मसम्भवः तदा शिवाचास्तव पावनक्षमः नतिभिर्नुतिभिस्मरीयपूजा विधिविद्यानसमाधिभिर्न तुष्टः धनुषामुसरेण सहस्रभिर्वा वदते प्रीतिकरं तदा करोमि वचसा चरितं वदामि शम्भोः अहमुद्योगविदासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या रुद्रता निर्गतासि विद्या हृद्या रुद्रता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्ते भाजनं राजमौले दूरीकृतानि दुरितानि
విదుర్వశాంసి సారం తదీయ చరితం నితరాం పిబంతం గౌరీ సమామిన సముద్ర సర్గకార్షైః సోమకళాధరమౌళౌ కోమలగణకంధరే మహామనసి స్వామిని గిరిజానాథే మామకహృదయం నిరంతరం రమతాం సారసనాథే నయనే తాదేవ కరౌ సయేవ కృత్యా ధ్యాయేయౌ యో భర్గం వదతి క్షేత్రే సదా చ న స్మరతి అతిమృదులౌ మమ చరణావతి కఠినం తే మనోభవాని స ఇది విచిత్సాం సంత్యజ శివతమాసిద్లౌ సహ ధైర్యాంకుశేన వికృతం రసాలపుష్యమతిసుందరయా పురహరశరణానే హృదయమే మహానం చిద్యంత్రైః ప్రకల్పకృత్యా మదమాయమనకలీయదయ్యాన్ పరిగృహ్యనయేన భక్తిరజ్వ పరమస్వానుపదం దృఢం నయాము సర్వాలంకారయుక్తాం సరళపదయుతాం సాధువృత్తాం సువర్ణాం సద్ది సంస్తూయమానాం సరసగుణయుతాం లక్ష్మీతాం దర్శనాఢ్యాం ఉద్యోగోసాభిషేకం యోగమానాంతరేకాం కళ్యాణీం దేవ గౌరీమహం కవితా కన్యకాం ప్రముఖానాం యుక్తం వా పరమశివకారుణ్య జలదే తతో దివ్యగురుత్వం నవమనసిరో దర్శనీయా హరి బ్రహ్మానౌతౌ దివ్యచరణౌ చమయుతౌ కథం శంభో స్వామిన్ కథయమనువేద్యోసి పురతః స్తోత్రేణాలమహం ప్రవర్షిణం దేవా విరించాదయః స్తోత్యానాం గణనా ప్రసంగ సమయే స్వామిగ్రహణ్యం విదుః మాహాత్మ్యాగ్ర విచారణ ప్రకరణే జ్ఞానాదృష్టోమవర్ దూతస్త్వం విదురుత్తమోత్తమ ఫలం శంభో భవ సేవకా ఇది శ్రీమ శంకరాచార్య పారాయణం సంపూర్ణం. తర్వాత అలా బయట చదువు అవి ఒకసారి రెండే నాలుగు చదివాను కదా ఆ నాలుగే చదువుతాను. ఇందు పంచభూతాలలో పంచమి మీరంతా డైలీ ప్రాక్టీస్ చేస్తారా ఇక్కడ? క్లాసులు అవుతుంది, వాళ్ళు ముందు అయిపోయారు. మా ఇండియా జస్ట్ రీసెంట్ గా అయింది. మధ్యలో బ్రేక్ వచ్చింది. మళ్ళీ పోండి న్యూ బ్యాచ్ ఉంటే నాకు చెప్పండి. జాయిన్ అవుతారా? మొన్నే ఒక బ్యాచ్ అయింది. అప్పుడే చెప్పాను ఐడియా చెప్తాను పేరు ఇచ్చినప్పుడు